ीप ज्योतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदािविनाय दीपज्योतिरमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाुद्धिविनाशाय दीपज्ञोतीनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदािविनाय दीपज्ञोतीनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा तत्र बुद्धिविनाशाय दीपज्ञोतीनमोस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदािविनाय दीपज्ञोतिर्नमोस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा सत्रबुद्धिविनाशाय दीपज्योती ज्ञोती नमोऽस्तु ते शुभं करोति कल्याणम् आरोह्यं धनसम्पदाुद्धिविनाशाय दीप ज्ञोतीनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा सत्रबुद्धिविनाशाय दीप ज्योतिनमोस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाय दीप ज्ञोतीनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा तत्र बुद्धिविनाशाय दीपज्योतिर्नोस्तुते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा धनसम्पदािविनाय दीपज्योतिर्नमोस्तुते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा तत्र बुद्धिविनाशाय दीपज्ञोतीनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदािविनाय दीपज्ञोतीनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा सत्रबुद्धिविनाशाय दीपज्ञोती न ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदािविनाय दीपज्ञोतीनमोस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा सत्रुबुद्धिविनाशाय दीपज्योतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोह्यं धनसम्पदुद्धिविनाशाय दीपज्योतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पद सत्रबुद्धिविनाशाय दीप ज्ञोतीनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा तत्र बुद्धिविनाशाय दीप ज्ञोतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा तत्र बुद्धिविनाशाय दीपज्योतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाय दीपज्योतिर्नमोस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा तत्र बुद्धिविनाशाय दीप ज्ञोतिनमोस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्ञोतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोह्यं धनसम्पदा शत्रुबुद्धिविनाशाय नमो शुभं करोति कल्याणम् आरोग्यं धनसम्पदािविनाय दीपज्योतिनमोस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाुद्धिं विनाशाय दीपज्योतिनमोस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा सत्रबुद्धिविनाशाय दीपज्ञोतीनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा सत्रबुद्धिविनाशाय दीपज्ञोती नमोऽस्तु ते शुभं करोति कल्याणम् आरोह्यं धनसंपदािविनाशाय दीपज्ञोतीनमोस्तु ते शुभं करोति कल्याणम् आरोह्यं धनसम्पदा शत्रबुद्धिविनाशाय दीपज्ञोतीनमास्तु ते शुभं करोति कल्याणम् आरोग्यं तत्र धनसम्पदािविनाशाय दीपज्योतिरमोऽस्तु ते शुभं करोति कल्याणम् आरोह्यं धनसम्पदाुद्धिविनाशाय दीपज्योतिनमोऽस्तु शुभं करोति कल्याणम् आरोग्यं धनसम्पदािविनाय दीपज्ञोतीन मास्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाुद्धिविनाशाय दीपज्ञोतीनमास्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाय दीपज्ञोतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्ञोतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदुद्धिविनाशाय दीपज्ञोतीनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाुद्धिविनाशाय दीपजोतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पद सत्रबुद्धिविनाशाय दीपज्योतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाुद्धिविनाशाय दीपज्योतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा तत्र बुद्धिविनाशाय दीपज्योतिरमोस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा तत्र बुद्धिविनाशाय दीपज्योतिनमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा सत्रबुद्धिविनाशाय दीपज्ञोतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा तत्र बुद्धिविनाशाय दीपज्ञोतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदािविनाय दीपज्योतिनमोस्तु ते कल्याणम् आरोग्यं धनसम्पदािविनाय दीपज्योतिनमोऽस्तुते शुभं करोति कल्याणम् धन सम्पदुद्धिविनाशाय दीपज्ञोती नमोस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पद सत्रबुद्धिविनाशाय दीपज्ञोती नमोस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पद ज्योतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदािविनाशाय दीप ज्योतीनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा तत्र बुद्धिविनाशाय दीपज्योतिनमोस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदािविनाशाय दीपज्ञोतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पद सत्रबुद्धिविनाशाय दीपज्योतिर्नमोस्तु ते शुभं करोति कल्याणम् ज्योतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदािविनाशाय दीपज्योतिनमोस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाुद्धिविनाशाय दीपज्योतिनमोऽस्तु शुभं करोति कल्याणम् आरोग्यं धनसम्पदुद्धिविनाशाय दीपज्ञोतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पद तत्र बुद्धिविनाशाय दीपज्ञोतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदुद्धिविनाशाय दीपज्योतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाय दीपज्ञोति न शुभं करोति कल्याणम् आरोग्यं धनसम्पदािविनाय दीपज्योतिनमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं धनसम्पदािविनाशाय दीपज्ञोतीनमोस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाुद्धिविनाशाय दीपज्ञोतीनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाय दीपज्योतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाुद्धिविनाशाय दीपज्योति नमो शुभं करोति कल्याणम् आरोग्यं धनसम्पदुद्धिविनाशाय दीपज्ञोतीनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाुद्धिविनाशाय दीपज्ञोतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाुद्धिविनाशाय दीपज्योतीनमास्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाुद्धिविनाशाय दीपज्योतीनमास्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदािविनाशाय दीपज्योतिनमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिं विनाशाय दीपज्योतिनमोऽस्तुते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाुद्धिं विनाशाय दीपज्ञोतीदमस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रबुद्धिविनाशाय दीपज्ञोतीदमस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा सत्रबुद्धिं विनाशाय दीपज्ञोतीनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा सत्रबुद्धिविनाशाय दीपज्ञोतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा य दीप ज्ञोतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाुद्धिविनाशाय दीपज्ञोतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पद शुभं करोति कल्याणम् आरोह्यं धनसम्पदािविनाशाय दीपज्ञोतिरमोस्तु ते शुभं करोति कल्याणम् आरोह्यं धनसम्पदाुद्धिविनाशाय दीपज्ञोतिनमोऽस्तु शुभं करोति कल्याणम् आरोग्यं धनसम्पदािविनाशाय दीपज्योतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाुद्धिविनाशाय दीपज्योतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदािविनाय दीपज्ञोतीनमोस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाुद्धिं विनाशाय दीपजोतिनमोस्तु ते शुभं करोति कल्याणम् आरोह्यं धनसम्पद सत्रबुद्धिविनाशाय दीपज्ञोतिनमोऽस्तु ते शुभं करोति <gameplay> कल्याणम् आरोह्यं धनसम्पदाुद्धिविनाशाय दीपज्ञोतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाुद्धिविनाशाय दीप ज्ञोतीन मास्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाुद्धिविनाशाय दीपज्योतिर्न मास्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीप ज्ञोतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्ञोतिनमोऽस्तु ते nice शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्ञोतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदा ीप ज्ञोतिनमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धन सम्पदा सत्रबुद्धि विनाशाय दीप ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदाुद्धिविनाशाय ज्ञोती न ते